हरि ओ पान्त्वस्मान् पुरुहूतवैरिबलवन् मातङ्गमाद्यद्घटा कुम्भोच्चाद्रिविपाटनाधिकपटु प्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्यप्रततसुनखरादारितारातिदूरप्रध्वस्तध्वान्तशान्तप्रविततमनसा भाविता भूरिभागै लक्ष्मीकान्तसमन्ततोऽपि कलयन् नैवेशितुस्ते समं पश्याम्युत्तमवस्तु दूरतरतोपास्तं रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत्खद्योतोपमविस्फुलिङ्गभसिता ब्रह्मेशक्रोत्कराः श्रीमद्विष्णङ्घ्रिनिष्ठातिगुणगुरुतमः श्रीमदानन्दतीर्थत्रैलोक्याचार्यपादोज्ज्वलजलजलसत्त्वंसवोऽस्मान् पुनन्तु वाचाम्यत्र प्रणेत्री त्रिभुवनमहिता शारदा भद्रस्मितश्री शारदेन्दुज्योत्स्ना भद्रस्मितश्रीधवलितकुभाप्रेमभारम्बभारा उत्कण्ठाकुण्ठकोलाहलजवविदिताजस्रसेवानुवृद्धप्राज्ञात्मज्ञानधूतान्धतमसुमनो मौलिरत्नाबलीनां भक्त्युद्रेगावगाढप्रघटनसघटात्कारसङ्घृष्यमाण प्रान्तप्राग्राङ्घ्रिपीठोत्थितकनकरजः पिञ्जरारञ्जिताशाग जन्माधिव्याध्युपाधिप्रतिहतिविरहप्रापकाणाङ्गुणानाम् अग्र्याणाम् अर्पकाणां चिरमुदितचिदानन्दसन्दोघतानां एतेषामेष दोषप्रभूषितमनसां द्वेषिणां दूषकाणां दैत्यानाम् आर्तिमन्धेतमसि विदधतां संस्तवेनास्मि शक्तः अस्याविष्कर्तुकामं कलिमलकलुषेऽस्मिन् जने ज्ञानमार्गं वन्द्यं चन्द्रेन्द्ररुद्रद्युमणिफणिमयोनायकाद्यैरिहाद्य मध्वाख्यं मन्त्रसिद्धं किमुत कृतवतो मारुतस्यावतारं पातारं पारमिष्ठ्यम् पदमपविपदः प्राप्तुरापन्नपंसाम् उद्यद्विद्युत्प्रचण्डां निजरुचि निगर बिभ्रद्भीमो भूयेयोऽभ्युदितदिनकराभङ्गदढ्यप्रकाण्डे वीर्योद्धार्यां गदाग्र्याम् अयमिह सुमतिं वायुदेवो विदध्यात् अध्यात्मज्ञाननेतायतिवरमहितो भूमिभूषामणिर्मे संसारोत्तापनित्योपशमदसदयस्नेहहासाम्बुपूर क्रोद्यद्विद्यानवद्युतिमणिकिरणश्रेणिसम्पूरिताशः श्रीवत्साङ्काधिवासोचिततरसरल श्रीमदानन्दतीर्थक्षीराम्भोधिर्विभिन्द्याद् भवदनभिमतं भूरि मे भूतिहेतुः मूर्धन्येषोञ्जलिर्मे दृढतरमिहते बध्यते बन्धपाशच्छेत्रे दात्रे सुखानां भजति भुवि भविष्यद्विधात्रे द्युभर्त्रे अत्यन्तं सन्ततं त्वं प्रदिशपदयुगेऽहन्तसन्तापभाजाम् अस्माकं भक्तिमेकां भगवत उतते माधवस्याथ सा भ्रोष्णाभीषु शुभ्रप्रभमभयनभू भूरिभूभृद्विभूति भो भ्राजिष्टुर्भूर्भूणां भवनमपि विभो भेदि बभ्रेव भूवे येन भ्रूविभ्रमस्ते भ्रमयतु सुदृशं बभ्रुवद्दुर्भृताशान् भ्रान्तिर्भेदावभासस्त्विति भयमभि भूर्भोक्षतो मायि भिक्षून् ये मुं भावं भजन्ते सुरमुखसुजनाराधितन्ते तृतीयं भासन्ति भासुरैस्ते सहचरचलितैश्चामरैश्चारुवेषाः वैकुण्ठे कण्ठलग्नस्थिरशुचिविलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ता कुचभरसुलभाश्लेषसम्मोदसान्द्राः आनन्दान् मन्द मन्दा ददति हि मरुतः कुन्द मन्दारनन्द्यावर्ता मोदान्दधाना मृदुपदमुदितोद्गीतकैः सुन्दरीणां कृन्देरावन्द्यमुक्तेन्द्वहि मगुमदनाहीन्द्रदेवेन्द्रसेव्ये मौ मन्दिरेऽस्मिन् अविरतमुदयन्मोदिनां देवदेव उत्तप्तात्युत्कटत्प्रकटकटकटध्वानसङ्घट्टनोद्यद्विद्युद्व्यूढस्फुलिङ्गप्रकरविकिरणोत्पाथिते बाधिताङ्गान् उद्गाढं पात्यमाना तमसि ततत इतः किङ्करैः पङ्किलेते पङ्क्तिर्ग्राम्णां गरिम्णा ग्लपयति हि भवद्वेषिणो विद्वदाद्या अस्मिन्नस्पद्गुरूणाम् हरिचरणचिरध्यानसन्मङ्गलानां युष्माकं पार्श्वभूमिं धृतरणरणिकस्वर्गिसेव्यां प्रपन्नः यस्तूदास्ते स आस्ति अधिभवमसुलभक्तेश निर्मोकमस्तप्रायानन्दं कथञ्चित् नवसति सततं पञ्चकष्टेति कष्टे चुक्षामान् वृक्षरक्षोरदखर नखरक्षुण्णविक्षोभिताक्षान् आमग्रानन्धकूपे क्षुरमुखमुखरैः पक्षिभिर्विक्षताङ्गान् भूयासृङ्मूत्रविष्टा